Hello everyone, welcome back to the channel Chandu's Travel World. Again with new video. స్వయంభుగా వెలిసిన శ్రీ నీలమలేశ్వర స్వామి వారికి పుష్యమాసంలో కృష్ణ షష్ఠిన అభిషేకం జరుగుతోంది. ఈ మాసంలో శివరాత్రి వచ్చే వరకు ప్రతి సోమవారం స్వామివారు ప్రత్యేకమైన అభిషేకాలు పూజలు అందుకుంటూ ఉంటారు. ప్రధాన ఆలయం ప్రస్తుతం రీకన్స్ట్రక్షన్లో ఉన్నందువలన స్వామివారికి అభిషేకం ఈ మండపంలోనే చేస్తున్నారు. ఉదయం 9:30కి అభిషేకం స్టార్ట్ అవుతుంది. ఈ మాసంలో అభిషేకం స్వామివారికి చేయించుట చాలా శుభప్రదంగా భావిస్తారు. ఇక అభిషేకం ప్రారంభమవుతోంది. कूर्मो देवता सुजलं गन्धः आसने विनियोगः परमस्य परमेष्ठ परब्रह्मणे परमात्मा देवता दैविका चन्द्रप्राणायामे विनियोगः ओं भोः ओं भवः ओं सवः ओं ममः ओं जनः ओं तपः ओं सत्यं ओं सरेण्डं भर्गो देवधीमहे धियो यो नः प्रचोदयात् ओमापोज्योतिर्गं ब्रह्मा भगवस्वरं भगवस्वरणं भगवस्वरं शुभाब्जां सहरे मुहूर्ते आद्य ब्रह्मणः देवरात्रे सूरः कल्पे वैकुंठरामं तटे कलयुगे प्रथमपादे जम्बोद्वीपे भरतवर्षे भरतखण्डे अस्मिन्मेरोः दक्षिणदिग्भागे श्रीशैलस्याम् आग्नेयप्रदेशे कृष्णाकावर्योः मध्यप्रदेशे दण्डकारण्यां भगवद्धामधारे सत्कुर स्वरूपते वेंकटपूर्णानंद लक्षानंद सुख वर्तमानेन व्यवहारिके चातुर्मानेन प्रभवासंवत्सराणां मध्ये कृष्णाकावर्योः मध्यप्रदेशे नन्दकारण्यां भगवद्धावतारे सद्गुरुस्वरूपत्रयोगां नीलमल्लसंवत्सराणां वर्तमानेन व्यवहारिके चन्द्रमानेन प्रभवासंवत्सराणां मध्ये ओं भगवः भगवान् संवत्सरे दक्षिणायने हेमन्तर्षो पुष्यमासे कृष्णपक्षे शोभा ओं सप्तम्यां बुधवासरः वासरस्थो मध्यवासरः ओं मध्यवासरः इन्द्रवासरयुक्तायां नक्षत्रं स्वयोगः स्वकर्णां नियमङ्गलां विशेषेण विदिष्टायाम् अस्यां सुवदतो नमोपासा संरक्षद्वारा श्रीपरमेश्वरवद्दिशां श्रीपरमेश्वरां प्रैत्यर्थं सद्गुरुश्री वेङ्कटपूर्णानन्दां यावज्जानमावाह मम नित्यकर्म सपदस्थानसमये प्रपञ्चां दस्थानादेकवारं रुद्राभिषेके प्रथमकलशपूजान्ते फलवतरवशां देशां जानकी नाम्ने फलवतरवशां वाजपेयीनाम्ने वरालम्बनाम्ने अस्माकं सहकुटुम्बानां फलवतरवशां वाजपेयीनां देशां श्रीदेवनाम्ने फलवतरवशां जगन्नां देशां देशां पानीनाम्ने अस्माकं सहकुटुम्बानां फलवतरवशां वाजपेयीनां देशां वरालम्बनाम्ने अस्माकं सहकुटुम्बानां क्षेत्रजां अभयाजरारोग्यसुन्दसन्तां सौभासफला नवाभ्यर्थम् इष्टकाम्यासते शुभाङ्कसदेकवाराम् अभिषेके विनियोगः ओं नमः प्रथमकलशपूजान्ते कृष्णे कलशं गन्धपुष्पक्षदादिप्रतिष्ठाम् ओं कलशस्थं विष्णुः कण्ठे ऋग्वेदसामवेदः अङ्गे दातृकलशां समसदाः आयां हृदयं शोदक्षणिकायकाः गङ्गे जैमनेशैव भोदासुरे संगे जयमने जैव गोदावसते नर्मदा सिंधु कावेरी भौमा भौवा सर्वं विश्वासमा वस्रवां देवता भवोर्भवस्तु वराभवं वं प्रसोदकेनां या भगवन्नामे कुजव्यां सम्प्रोक्षां वं गंगे जयमने जैव गोदावसते नर्मदा सिंधु कावेरी जलेस्मिन् सन्निधं करो आदिरतंग भद्रादि कृष्णवर्णपगे तमे भाग्यवती गंगापगे वमा भव
सर्वान् देवता पपोद्भवस्य वराभवं कलशोदकेन व्यापकन्नाने प्रसोदकेन व्यापकन्नाने द्रव्यां सम्प्रोक्ष देव आत्मानं सम्प्रोक्ष निर्विघ्नेन समावद्महारुद्रार्चनं कृष्णे ओम गणानां त्वां गणपतिगं भवां च वेङ्कटेन वहस्समसं ज्येष्ठराज ब्रह्मणां ब्रह्मप्राण संलपन् नदविश्वसाधनं ओम लं नमस्ते हृदये त्वमेव रक्षस्वं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं कर्तासि त्वमेव केवलं कर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं कल्पितं ब्रह्मासि त्वं साक्षादात्मासि नित्यं कृतं वस्मि सत्यं वस्मि अवतु माम् अवतवक्तारम् अवस्रोतारम् अवधातारम् अवधातारम् अवानसामवशिष्टम् अवपश्चादादो अवप्रतदादो अवोत्तरादादो अवचोट्वादादो अवधरादादो सर्वतो मां पाहि पाहि समन्तातो त्वं वाग्मयस्त्वं तन्मयः त्वमान्मयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दयोऽसि त्वं प्रत्यस्त्वं ब्रह्मासि त्वं ज्ञानमयोऽसि सर्वं जगदं तत्सदे सर्वं जगदं तैरजमिषते सर्वं जगदं तैतक्षेते त्वं भो विरापनलो निलो नम्भः त्वं चत्वारि वा प्रतिपदापदाने त्वं करत्रयसः त्वं देहत्रयसः त्वं कालत्रयसः त्वं मूलत्रयसः नित्यं त्वं शक्त्यात्मकः त्वं योगिनो जायन्त नित्यं त्वं ब्रह्मस्त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमावस्त्वं ब्रह्म भगवस्वरं गणादिर्वरमस्तादिवर्णादिन्द्रम् अनस्पराः परतराः अर्धेन्द्रशतं तानेन रुद्धं ऋतुमनस्वरूपं नकारः पूर्वरूपं नकारो मध्यमरूपम् अनस्पराङ्गस्थरूपं दिन्दरुत्तररूपं आयुषं भानं तं विदामन्दहे सैषागानेश विद्या गणकृषः निश्चिद्गाचन्द्रः श्रीमहागणपतिदेवताम् ओं गं गणपते नमः यदन्तं प्राणं वासं अभयं वरदं मस्य धर्मभदं गं गणपते स्वामी स्वाहा मयोरेषात्महे गुरुरूपाय धीमहि तन्नो गणेशप्रचोदयात् सद्गुरुस्वरूप श्रीमन्महागणपते नमः मनसा विष्णुपार्थनमस्कारां समर्पयामि अन्नो सहायनं मूलेन जानमावाहनपूजां आदृष्टे ओंकारं सुन्दरं चिन्नञ्जगनः कामदं मोक्षदं तस्मै ओंकारे नमो नमः आर्योः अर्घ्यमर्घ्यं समर्पयामि सर्वं देवं सर्वव्यापनमेश्वरं लिङ्गं पूजये नित्यं देवाय नमो नमः आर्योः पाद्यं समर्पयामि ओं गं गं सह ओं भद्रं सुगन्धं पुष्टभद्रं वरपारं मृत्योर्मुख्यं प्रदातो स्वभोः सहजो धों मकारविञ्जोः मगे आचमनीं समर्पयामि इदं सत्यं परमपुरुषं विष्णुपिङ्गलं विरूपाक्षं विश्वरूपाय वै नमो नमः पवित्रस्नानं समर्पयामि वामदः आवाहनार्थे प्राणिपे विनियोगः ओम असुरदेवरस्मात् व्यक्तपिप्लनमिहनोदेह भोगं जोगश्रेयं सर्वदं मर्यान सृष्टे ओम आवहद भवान् स्थापद भवान् सुप्रसन्नो भवान् वरद भवान् शान्त भवान् अवतुसन्तात्मना सम्पदः असद वायोः वायुरग्नेः पृथिव्याः वर्षाः वसुदेव्योन्नम् अन्नात्प्रः सवाजेषवृषोन्नतम्यः एवं दक्षिणपक्षाः अयमात्मा यादेव सर्वभूतेषु गुरुभेदभूता नमस्ते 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 नमो नमः आवाहनं समर्पयामि ओं मदः ओं सर्वपापक्षाते वज्रपुत्राभिषेके विनियोगः ओं माप्यासमेदेवस्त्वं भविष्यम् आवासङ्गते स्थापयामि ओंकारमन्त्रः कामब्रह्मोक्षितं तस्मै ओंकाराय नमो नमः नमस्ते देवदेवेश नमस्ते परमेश्वर नमस्ते वृषभारूढानकाराय नमो नमः महादेवं महात्मानं महापुराणं महापापहरं वन्दे मकाराय नमो नमः शिवं शान्तं जगन्नाथं लोकानहकारणं शिवमेकं परं वन्दे श्रीकाराय नमो नमः वाहनमृषभोजश्च वासके कण्ठपूर्णं वामे शिवं वन्दे मकाराय नमो नमः हस्तार्विञ्जो मकाराय नमो नमः गुरुदेवं सर्वव्यापनमेश्वरं यल्लिङ्गं पूजये नित्यं यकाराय नमो नमः वां गौं गौं सह वं गोः वस्तुवः वां ह्रीं ग्रां सुगन्धं पुष्टवर्धनं
वरवार्गमे वन्दनान् मृत्योर्मक्षयममदादो सुवर्पवर्गोः सहजो गौवों तान् यज्ञसुवासरवानवजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा प्राणानां विषाणुगः तेनान्नेनाप्याय स्वाहा नमो रुद्राय विष्णवे मुच्चर्मे बाहे ओम नमो भगवते रुद्राय विष्णवे मुच्चर्मे बाहे ओम शांति सज्जो जातं प्रपज्याम सज्जो जाताय वै नमो नमः भवे भवे नाथ भवे भवस्मवान् भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमदनाय नमः सर्वबोधमनाय नमो मनोन्मनाय नमः अघोरेभ्यो घोरघोर्द्रेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्तेऽस्तु रुद्रोभ्यः पुष्परसाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानां ईश्वरः सर्वभूतानां ब्रह्माधिपते ब्रह्मा शिवो मे अस्तु सदा शिवो ओं त्र्यम्बकं यजामहे सुगन्धं पुष्टिवर्धनं वरवार्गमे वन्दनान् मृत्योर्मुक्षयमामृतात् तामग्नवर्णां तपसा ज्वलन्तीं वैरोचनीं कन्मपवलदृशां दुर्गां देवीं शरणमहं प्रपद्ये सितरसे नमः ओम नमो भगवते रुद्राय ओम नमस्ते रुद्रमन्यववदुषवे नमः नमस्ते अस्तु धन्वने बाहुभ्यां ददे नमः शिवतमा शिवं बभोवदेदनः शिवासरव्याया तृतयानोर्ध्रमणया यादिर्दुषोदनुरघोरापावगासने तयानस्तनवासं दमया गिरसं दापिषागशैः यामिषं गिरसं दहस्निभृतस्तवे शिवाङ्गिपदां कुरुमहि गुंसेः पुरुषं जगतो शिवेन वससा त्वा गिरसाक्षावसामसे यथा नः सर्वमिवेदयस्मगं सुनसतो अज्झवोचति वक्ता प्रथमो दैव्योऽभिषगो अहीगुस्तु सर्वां जम्बजन् सर्वामाश्रयाधान्याम् असौ यस्ताम्रो अर्णवत बभ्रस्व मङ्गलः ये चैमां रुद्राभितो दिक्षो सुदासहस्तसो वैशाखं येडयेमहे असव्यो वसर्पदनीलग्रे वो विलब्धः उदयनं गोपा अदृसन्नदायाः उदयनं विश्वा बुधवृक्षोमर्यदनः नमो अस्तनीलग्रे वायसहस्राक्षाय मीडसे अतो ये अस्य सत्त्वानोऽहं तेभ्यो करन्नमः प्रमुञ्चदन्वनस्तमपयोरात्मयोज्याम् यास्ते हवः पराता भगवो भवान् अवतश्च धनस्पगं सहस्राक्षसदे सदे निशेर्विशल्यानामका शिवो नः सुमना भव विद्युं धनः कपर्जनो विसर्जो बाणभागं वद अनेशं नष्टैषवाभरस्य संकृतिः या देहि धर्मे दृष्टमहस्ते बभूवदेतनः तयास्मान् विस्पतस्तमयक्ष्मया परिद्भुजा नमस्ते अस्वाय विष्णवे उभाभ्यां ददे नमो बाहुभ्यां वदन्वने परिदेदन्वनो चेदस्मान् नक्तविस्रः अतो सवारे अस्मन्नदहितं सम्भवे नमः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्रिपुराराज्ञकालाय कालाय वृच्चं जया सर्वेश्वरा सदा शिवाय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवे नमो हिरण्यवाहवे सेनामृताङ्कृतये नमो नमो वृक्षेभ्यो अर्केशेभ्यः पशूनां पतये नमो नमः सस्पृङ्गेनां पतये नमो नमो बब्लसाय विव्याधनेन्नानां पतये नमो नमो अर्केशायोपवीतने पुष्टानां पतये नमो नमो भवस्तहेक्षै
जगतां पतये नमो नमो रुद्राय रागिनेक्षेत्राणां पतये नमो नमः सोदायाहं च यवनानां पतये नमो नमः नमो रोहिताय सपतये वृक्षाणां पतये नमो नमो मन्त्रणे वानिजाय कक्षाणां पतये नमो नमो भवन्तये वारवस्पदा व्यौषधीनां पतये नमो नमः उच्चैर्घोषाय कन्वयते पत्तीनां पतये नमो नमः कृष्णभीता यदासत्त्वनां पतये नमः नमः सहमानाय व्याधिनेनां पतये नमो नमः ककुभाय निषङ्गने सेनानां पतये नमो नमः शङ्गनां किषुं तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते सायूनां पतये नमो नमो निचेरवे परिचरां यारण्यानां पतये नमो नमः सृकाविभ्यो जुगागुं सभ्यो मुष्पदां पतये नमो नमः सिमभ्यो नक्तं चरभ्यः प्रगन्तानां पतये नमो नमः वृष्णेचने गिरजराज कुलञ्चानां पतये नमो नमः नम यशमभ्यो धन्वाविद्यभ्यश्च वो नमो नमो आदन्वानेभ्यः प्रदधानेभ्यश्च वो नमो नमः आजश्चभ्यो विसृजभ्यश्च वो नमो नमो स्वभ्यो विद्रभ्यश्च वो नमो नमः आसेनेभ्यश्च जानेभ्यश्च वो नमो नमः स्तभ्यो जागुर्भ्यश्च वो नमो नमः शिष्यभ्यो दावद्भ्यश्च वो नमो नमः सभापतिभ्यश्च वो नमो नमः अस्पेभ्यो स्वपतिभ्यश्च वो नमः नम आव्यादनेभ्यो विद्यन्तेभ्यश्च वो नमो नमः वगनाभ्यस्रगं पदेभ्यश्च वो नमो नमो वृस्तेभ्यो वृस्तपदेभ्यश्च वो नमो नमो व्रादेभ्यो व्राद्यश्च वो नमो नमो जनेभ्यो गणपतिभ्यश्च वो नमो नमो विरोपेभ्यो विस्परोपेभ्यश्च वो नमो नमो महभ्यः क्षल्लकेभ्यश्च वो नमो नमो रतिभ्यो रतेभ्यश्च वो नमो नमृतेभ्यः नमृतेभ्यश्च वो नमो नमः सेनानिभ्यश्च वो नमो नमः क्षत्रभ्यश्च वो नमो नमः सक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मालेभ्यश्च वो नमो नमः पञ्चसेभ्यो विषादेभ्यश्च वो नमो नमः यशभ्यो दन्तभ्यश्च वो नमो नमो मृगयभ्यश्च वो नमो नमः सभ्यश्चपतेभ्यश्च वो नमः ॐ नमो भवाच रुद्राच नमः सर्वाच वशपतये च नमो नीलग्रीवाच दिगन्ताच नमः कवर्धने जौयुक्तकेशाय च नमः सहस्राक्षाच नमो धन्वने देवशिष नमो वृद्धाच संवृद्धने च नमो अग्रयाच प्रथमाच नमः आशवेजाय नमः शीघ्रयाच शीघ्राच नमः भूर्म्याच वसुसहज द्वेभ्याच नमो ज्येष्ठाच कनिष्ठाच नमः पूर्वजाच परजाच नमो मध्यमाच पगल्भाच नमो जगन्याच बुद्ध्याय नमः सोऽध्यापदसर्याच नमो याम्याच क्षेम्याच नमः वरवर्याच कल्याच नमः श्लोक्याच वसान्याच नमो वन्याच कथ्यनमसमसश्रवाच नमः आशसेनाच सर्वसूराचादन्ततेज नमो मनेश वरोधनेश नमो बिल्मनेश अनुदाय जपच्चाच नमः शाप्याच नेप्याच नमः सोज्यासरस्याच नमो नाज्याच वैसन्ताच नमः कोप्याच वर्षाच नमो वर्षाच वर्षाच नमो मेघ्याच विद्युच्चाच नम ईद्रजादप्याच नमो वाच्याच रेश्मयाच नमो वास्तव्याच वास्तुपाच
ఓం హర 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 నమః సోమాచ రుద్రాచ నమస్తామ్రాజనాచ నమః సంఘాచ పశుపతయే నమ ఉగ్రాచ భీమాచ నమో అగ్రే వదాచ దూరే వదాచ నమో నమో వక్షేభ్యో అరికేశేభ్యో నమస్కారాయ నమః సంభవే చ మయో భవే నమ సంకరాచ మయస్కరాచ నమః శివాచ శివధరాయ నమస్తీక్షాచ గోల్యాచ నమః భార్యాచ భార్యాచ నమః ప్రతరణాయ చోత్తరణాచ నమః ఆచార్యాచ లాజ్యాచ నమః శుష్కాచ వేన్ నమ ఊర్మ్యాచ సూర్మ్యాచ నమః పర్ణాచ పద్మశిష్టాచ నమో పగురమాణాచ విఘ్నదేశ నమ ఆకృతే చ ప్రయునమో వక్రకేభ్యో దేవానాగం హృదయేభ్యో నమో విక్షీణకేభ్యో నమో జన్వత్కేభ్యో నమః హృదయేభ్యో నమ ఆమే వత్కేభ్యః ద్రావే అంతసస్పదే దరిద్రన్నేన లోహిత येषां पुरुषाणामेषां पशूनां माभिर्मा रोमो येषां किञ्चन ममतो यातिर्शिवादनो शिवा विश्वाः विषीं शिवा रुद्रश्विन्द्रियानो मृजीवसे यमभीराय प्रपरामेवदम् यथा नस्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननादरम् बुडानो रुद्रो नमस्तेराज नमसामरे मदे यश्चं दयो समृतसवप्रदो मानो महां तपदामानो अर्भकम् मा रक्षांच देव ओषधाचन शर्म यत्तुवर्धाः रण्डसेवानं मृगन्न देववपहस्तमग्रम् बुडाजरद्रे रुद्रस्तवानो अन्यं ते अस्पन्नवदन्तसेनाः परिणवोनः समना भवाम् परमे वक्ष आयुधं ददाज कृत्यं वसान आज रघुनाकं बिभ्रदाकहे विगिरतां यास्ते सहस्रगं हेदयो नमस्पन्नवदाः सहस्रान् सहस्रदा बाहुवो तव यदयाः तासामेषानोपगवः पराशि रामकाकृते सहस्रान् सहस्रशो ये रुद्रादपुण्याम् तेषाकं सहस्रयोजनकृतन्वार्धन्वसे तस्मन्महच्चर्णवे अन्तरक्षेव वाहते नीलग्रे वासतिकण्ठाः सर्मदमक्षमाजराः नीलग्रे वासतिकण्ठाः नीलग्रे वासतिकण्ठाः सर्मदमक्षमाजराः नीलग्रे वासतिकण्ठादिवगं रुद्रावस्तिराः ये वृक्षेरसस्कन्धरा नीलग्रे वाविलवदाः ये बोधानां ममदयोगिसिकाशक्तवर्तिनः ये निर्पदप्रतिपत्रनाम्नो ये वदां प्रदानकृतः ये तीर्थं प्रप्रतिगावन्तः ये दावन्दश्च भूया ॐ ह्रीं वरवारगमे वन्दनां मृत्योर्मुक्षयमामृदादो तामज्ञवर्णां तपसाचरं दें वैरोजनीं कर्मयुतां दुर्गां देवीं शरणमहं प्रवदामि नमः तमश्च मे कामश्च मे सोमश्च मे भद्रं च मे तेजश्च मे यशश्च मे भगश्च मे नवनं च मे देवश्च मे बुधश्च मे विश्वं च मे महश्च मे नौमिश्च मे ज्ञानञ्च मे सुसंसोत मे शिरञ्च मे अमृतञ्च मे कुञ्च मे नामयश्च मे जीवागश्च मे सुधाय पञ्च मे न भद्रं च वीरं च मे शगं च मे शिरं च मे शोधानं च मे वां दशां देहीं ओंकारमन्त्रसंयुक्तं नित्यं जायन्त योगिनः कामदं मोचदं तस्मै ओंकाराय नमो नमः नमस्ते देवदेवेश नमस्ते परमेश्वर नमस्ते भगवानाकाराय नमो नमः महादेवं महात्मानं महाभजगणानं महाबाबहं वन्दे मकाराय नमो नमः शिवं शान्तं जगन्नाथं लोकामृतकालं शिवमेकं वरं वन्दे श्रीकाराय नमो नमः वाहनमृषभोजश्च वासके कण्ठपूर्णं वामे चतुरं वन्दे भगाराय नमो नमः चतुर्देवं सर्वज्ञापनमेश्वरं
जल्लिंगं पूजये नित्यं जकाराय नमो नमः वां रां दों सह वां भोगवृतं सुगन्धं पुष्टवर्धनं वरवारयमे वन्दनां मृत्योर्मुक्षयमामृतामदों सुवत्मवद्भोः भवं तां यज्ञसुवर्णमहे वृक्षभेद्वाः प्राणानां तत्त्वमामशान्तिकः तेनान्नेनाभ्यायस्व नमो रुद्राय विष्णवे मच्चर्मे बाहे ओं नमो भगवते रुद्राय विष्णवे मच्चर्मे बाहे ओं सां दस्सां देहे ओं नमस्ते वर्मः उदयस्नानं समर्पयामि ओं नमस्ते वाय नमः वस्त्रयज्ञं समर्पयामः वां समकाय नमः वां जयकदम्ताय नमः वां कपलाय नमः वां गजगन्धिकं वां विघ्नराजाय नमः वां गोमकेतवे नमः वां गणाधिष्ठाय नमः वां राजन्धाय नमः वां हेरुन्धाय नमः वां वक्रतुण्डाय नमः वां स्कन्दपूर्वजाय नमः वां कुमारगुरवे नमः वां विश्वोत्तराय नमः वां श्रीमन्महागणाधिपतये नमः वां केशवाय नमः वां नारायणाय नमः वां दामोदराय नमः वां शङ्करगणाय नमः वां वासुदेवाय नमः वां बद्धन्नाय नमः वां नारसिंहाय नमः वां अच्युताय नमः वां जनार्दनाय नमः वां वेन्द्राय नमः वां हरये नमः वां श्रीकृष्णमहादेवब्रह्मणे नमो नमः वां गुरुभूजामलभयामि वां जगन्पतये नमः वां वेदान्ताय नमः वां वोद्भाय नमः वां वोद्भलिङ्गाय नमः वां हिरण्याय नमः वां हिरण्यलिङ्गाय नमः वां सवर्णाय नमः वां सवर्णलिङ्गाय नमः वां दिव्याय नमः वां दिव्यलिङ्गाय नमः वां भवाय नमः वां भवलिङ्गाय नमः वां सर्वाय नमः वां सर्वलिङ्गाय नमः वां शिवाय नमः वां शिवलिङ्गाय नमः वां ज्वलाय नमः वां जललिङ्गाय नमः वां आत्माय नमः वां आत्मलिङ्गाय नमः वां परमाय नमः वां परमलिङ्गाय नमः वां ज्योतिग्रहाय नमः वां चन्द्रग्रहाय नमः वां अङ्गारकाय नमः वां बुधाय नमः वां सहस्रपतये नमः वां शुक्राय नमः वां शनेश्वराय नमः वां राहवे नमः पूजां प्रकल्पयामि धूपमाघ्रापयामि नमः वां साक्षात् दर्शयामि नैवेद्यं प्रकल्पयामि नमः वां दर्शयामि वां नक्षत्रेन्द्रं सजीवरं अनुष्टप्तः श्रीमिन्द्राक्षेत्रान् महात्मदेशं इंद्रोवाच इंद्राक्षे नाम गौरी साकंबरे देवे दुर्गानां नित्यानंदेन राहारे नित्याराजे नमस्ते साच्चायने महादेवे त्रिलकण्ठा महादेवाः सावित्री सावि गायत्री ब्रह्मणे ब्रह्मवदने नारायणे वज्रकाले रुद्राले कृष्णपिङ्गला अग्निज्वाला रौद्रमगे कारणपद्मने मेघस्पना सहस्राक्षे विषदाङ्गी जडोदरे महोदरे मुक्तकेशे गौरवमहाबला
वरदानं दानोदहन्त्रे सुमत्वयाम् शिवदोदेकराजेनाकक्षुर्जभरंस्तरे इन्द्रानेन्द्ररूपाचान्द्रसिद्धिपरायणे सदा सम्मोहने देवि सुन्दरे भुवनेश्वरे एकाक्षरे परब्राह्मणे तोरसोष्मवर्धने महिषासुरहन्त्री चाचामुण्डासप्तमातृकान् नारायणार्थविभीषभि करुणित्रयम्बके गौरी नारायण नमस्ते त्वं आभरणार्थपदां समर्पयामः कुमारिकां परिणयां पतिपूजां मादरसे ॐ समकाय नमः కనుమలో వెలిసి ఉన్న శ్రీ నీలమల్లేశ్వర స్వామివారి ఆలయం ఎంతో ప్రత్యేకమైనది. ప్రతి ఏడాది మహాశివరాత్రి సమయంలో తిరునాళ్ళు ఎంతో వైభవంగా జరుగుతాయి. ఆహ్లాదకరమైనటువంటి స్వామివారి ఆలయం ఫుల్ వీడియోని త్వరలోనే అప్లోడ్ చేయడానికి ట్రై చేస్తాను. తప్పకుండా చూడండి. ఈ వీడియో మీకు నచ్చినట్టయితే మీ ఫ్యామిలీ అండ్ ఫ్రెండ్స్తో షేర్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్. Please like, subscribe and tap the bell icon.